प्रणवः मुखर्जी डिसेम्बर मासस्य 11 दिनाङ्के 35-19-तमे वर्षे बङ्गालप्रदेशस्य वीरभूमजनपदे जातः अयं भारतस्य 13th राष्ट्रपतिः, उत्तमः वित्तमन्त्री, रक्षामन्त्री, विदेशमन्त्री, पत्रकारः, अभिभाषकः च आसीत्। तस्य पिता कामदा किङ्करः मुखर्जी भारतस्य स्वतन्त्रतासेनानी आसीत्, येन 10 वर्षाणि यावत् कारावासे व्यतीतानि। सः वीरभूमस्य सूरी विद्यासागर महाविद्यालयात् शिक्षां प्राप्तवान्, यश्च महाविद्यालयः कलकत्ता विश्वविद्यालयात् एव सम्बद्धः आसीत्। अनन्तरं सः कलकत्ता विश्वविद्यालयात् इतिहास राजनीतिशास्त्रादीनां शिक्षां प्राप्तवान्। जुलै मासस्य 13 दिनाङ्के 57-19-तमे वर्षे तस्य विवाहः शुभ्रा मुखर्जी महोदयया सह अभवत्। आरम्भे सः प्राध्यापकरूपेण कार्यं कृतवान्, अनन्तरं सः पत्रकारिताक्षेत्रे प्रविष्टवान्। तस्य संसदीयजीवनस्य 69-19-तमे वर्षे राज्यसभातः आरम्भः अभवत्। 73-19-तमे वर्षे सः औद्योगिकविकासविभागस्य केन्द्रीय उपमन्त्रीरूपेण मन्त्रिमण्डले सम्मिलितः जातः। 82-19-तमे वर्षे सः भारतस्य वित्तमन्त्री अभवत्। 84-19-तमे वर्षे यूरोमनी पत्रिकायाः सर्वेक्षणे तस्य नाम विश्वस्य 5 सर्वश्रेष्ठवित्तमन्त्रिषु आगतम्। 87-19-तमे वर्षे राजीवगान्धिना सह विवादकारणात् सः काङ्ग्रेसदलं त्यक्त्वा स्वस्य राष्ट्रियसमाजवादी काङ्ग्रेस नामकस्य एकस्य राजनीतिकदलस्य निर्माणं कृतवान्, किन्तु 89-19-तमे वर्षे पुनः काङ्ग्रेसदले प्रविष्टवान्। कालान्तरे सः भारतस्य वित्तमन्त्री, विदेशमन्त्री, रक्षामन्त्री भूत्वा सेवां कृतवान्। सः अन्ताराष्ट्रिय मुद्राकोषस्य, विश्ववित्तकोषस्य, एशियाई विकासवित्तकोषस्य तथा च अफ्रीकी विकासवित्तकोषस्य प्रशासकसमित्याः सदस्यः अपि आसीत्। जुलै मासस्य 25 दिनाङ्के 12-20-तमे वर्षे सः भारतस्य राष्ट्रपतिः अभवत्। 7-20-तमे वर्षे तस्मै पद्मविभूषणसम्मानं प्रदत्तम्, तथा च 19-20-तमे वर्षे सः भारतरत्नसम्मानेन सम्मानितः कृतः। राजनीतिक्षेत्रे भूत्वा अपि तस्य छवि स्वच्छा आसीत्। राष्ट्रियस्वयंसेवकसङ्घेन सह अपि तस्य सम्बन्धः मधुरः आसीत्। अगस्तमासस्य 10 दिनाङ्के 20-20-तमे वर्षे सः स्वास्थ्यसमस्याकारणात् दिवङ्गतः जातः। सः कोरोनापीडितः अपि आसीत्। सः स्वप्रतिभया भारतस्य नाम अन्ताराष्ट्रियक्षेत्रे प्रकाशितं कृतवान्।